எல்லாரும் தாயாரையும் பெருமாளையும் பிரார்த்தனை பண்ணுங்கோ, ஸ்மரணை பண்ணுங்கோ. అందరూ మీ యొక్క ఇష్టదేవతను కులదేవతను ప్రార్థన చేయండి. எல்லாரும் உங்களுடைய இஷ்டதேவத்தை குலதேவத்தையை பிரார்த்தனை பண்ணுங்கோ. ஓம் அஸ்மத் குருப்யோ நமஹ, ஓம் அஸ்மத் பரமகுருப்யோ நமஹ, ஓம் அஸ்மத் பரமேஷ்டி குருப்யோ நமஹ, ஓம் அஸ்மத் சர்வகுருப்யோ நமஹ. प्रणम्य शिरसा देवं नारायणमशेषगं रमा वक्षोजकस्तूरी पंकमुद्रित वक्षसं श्रियः पतिमहं वन्दे श्रीवैकुण्ठनिकेतनं पंचरात्र प्रवक्तारं आद्यं नारायणं गुरुं शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये. यस्यद्विरदवक्त्राद्याः पारिषद्याः परस्सतं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये. అందరూ సంకల్ప ముద్రలో కూర్చోండి. సంకల్ప ముద్రలో కూర్చోండి. எல்லாரும் సంకల్ప ముద్రలో ఒకాందుకోంగో. మీ యొక్క గోత్రములు, నామధేయ నక్షత్రము, మీ కుటుంబంలోని సభ్యుల యొక్క నామధేయ నక్షత్రము మనసులో ఒకసారి సంకల్పించండి. సంకల్ప విధానం తెలిసిన వారు సంకల్పాన్ని చేయండి. సంకల్ప విధానం తెలియని వారు స్వామివారిని అమ్మవారిని ప్రార్థన చేయండి. எல்லாரும் உங்களுடைய கோத்திரம், நாமதேய நட்சத்திரம், குடும்பத்தில் எல்லாருடைய நாமதேய நட்சத்திரம் மனசில் ஒரு வாட்டி சங்கல்பம் பண்ணுங்கோ. சங்கல்ப விதானம் தெரிஞ்சவா சங்கல்பத்தை பண்ணுங்கோ. சங்கல்ப விதானம் தெரியாதவா தாயாரையும் பெருமாளையும் பிரார்த்தனை பண்ணுங்கோ. சர்வேஷாம் பக்தஜனானாம் க்ஷேமஸ்தைரிய விஜய வீரிய அபய ஆயுராரோக்கிய ஐஸ்வர்ய அபிவிருத்தியர்த்தம் தர்மார்த்த காமியமோக்ஷ சதுர்வித பலபுருஷார்த்த சித்தியர்த்தம் மனோவாஞ்சதா फलसिद्ध्यर्थम राजद्वारे सर्वकार्य अनुकूलता सिद्ध्यर्थम आरोग्य दृढ़गात्र वज्रशरीराभिवृद्ध्यर्थम लोकक्षेमार्थम श्री पद्मावती श्रीनिवास कृपाकटाक्ष सिद्ध्यर्थम कल्याण महोत्सवम आचार्य मुखेन अद्य करिष्ये सर्वं श्री वेंकटेशार्पणमस्तु. गोविंदा गोविंदा.
सप्त मधो मते मधो मता सजान सज्ञा सोमेन सोमोहस्यभ्यां पच्चस्व सरस्वत्यै पच्चस्व गायसूत्रां पच्चस्व परे दोषिं ददा सुतज्ञा सोमो यवोत्तमज्ञा हवेः धन्वायो नर्यो अप्सन्तरा सुषावसोम भद्रेभिः वायो पूतः पवित्रेण प्रां सोमो अतिद्रुतः इन्द्रस्य युज्यः सखाः वायो पूतः पवित्रेण प्रत्यां सोमो अतिद्रुतः इन्द्रस्य युज्यः सखाः पुनादेव परश्रुतज्ञ सोमज्ञ सूर्यस्य दुहिता तारेण शस्पततनः ब्रह्मक्षत्रं भावते तेज इन्द्रियज्ञ सूरया सोमस्तुत आसुतो मदाय शुक्रेण देवदेवताप्यवृद्धिरसेनान्नै यजमानाय देहे कुविदङ्गय वामन्तो यवञ्चिद्यथा दान्त्यनुपूर्वं वियोयां विहेषां कृणुषि भोजनानि ये परशिषो नमा उक्त्यन्न जग्मुः उभयामग्रेतोऽस्यभ्यां वा सरस्वत्यै स्वेन्द्रायत्वा सुत्रां केशते योनिस्तेजसे त्वा वीर्यायत्वा बलायत्वा नानाहि वां देवहे तज्ञ सदस्कृतं मासज्ञ वृक्षाधां परमे व्योमन् सुरात्वमसे सुष्मिने सोम एष मामाहिज्ञ से स्वाञ्योने मा विसन्ते उभयामगृहेतोऽस्याश्विनन्देजः सारस्वतं वीर्यमैन्द्रं बलम् केशते योनिर्पादाय त्वानन्दाय त्वामहसे त्वा तेजोऽसि तेजोमये धेहि वीर्यमसि वीर्यं मये देहि बलमसि बलं मये देह्योजोऽस्योज मये धेहि मन्युरासि मन्युं मये धेहि सहोऽसि सहो मये धेहि व्याघ्रं विषोजिभो मृगञ्च रक्षाते येनं पादत्रिनग्नहव्यसेमं त्वग्नहसः यदा पिपेष मातरं पुत्रः प्रमोदितो धयन् एतत्तदग्ने अनृणो भावां न्यहतो पितरो मया सम्प्रजस्थसम्मा भद्रेण वृन्दां विप्रजस्थविमा पापेन वृन्दां देवा यज्ञमादन्ददभेषजं विगजास्विना वाचा सरस्वते विषगिन्द्रायेन्द्रियाणि दधातः दीक्षाये रूपज्ञ स
बाष्पाणि प्रायणे यस्य तोक्माने त्रयस्यारोपज्ञ सोमस्य लाजा सोमाज्ञ शवो मधो आदित्यरूपं मातरं महावीरस्य नग्नहोः रूपमुपसदामेतत्स्वरासोता सोमस्य रूपं एतस्य परेष्वत्परे शिष्यते अश्वेभ्यां दुर्भं भेषजमिन्द्रायेन्द्रज्ञ सरस्वत्या आसन्दे रूपज्ञ राजा सन्दे वेद्ये कुम्भे सोराधाने अन्तर उत्तर वेद्या रूपङ्कारतरभिषगे वेद्या वेदे समाप्यते बर्हिषा बर्हिरिन्द्रियम् योपेन योपाप्यते प्रणेत अग्निरग्निना अव्यर्दानं यदश्विनाग्नेऽध्वं यत्सरस्वते इन्द्रायेन्द्रज्ञ सदस्कृतं पत्नीशालङ्गार्हपत्याः प्रेषाणाप्नोत्या प्रेभेरा प्रेर्यज्ञस्य याजभेरनो याजान्वषट्कारेभिराहोते अशुभ्रपशूनाप्नोति पुरोलाशैर्हवेज्ञस्य छन्दोभिः सामिधेनेर्याज्याभिर्वषट्कारान् धानाकारं भस्वक्तावपरे वापपयोदधि सोमस्य रूपज्ञ हविष आमिक्षावाजेन मधो धानानाज्ञरूपं गोपालम्बरे वापस्य गोधूमाः सक्तो नाज्ञरूपं पदारमुपवागाकरं रूपं यद्यवादध्नो तर्कं भूनि सोमस्य रूपं भाजेन सौम्यस्य रूपमामिच्छा प्रत्यारोपः यजदधायरूपं प्रादाये यजामः अर्धरजरूपाणारूपं पदेनाप्नोतिविदाः मानवे शस्त्राणारूपं मयसा सोमाप्यते सरस्वत्या तृतीयमाप्तज्ञ सवानम् वायव्यैर्वायव्यान्याप्नोति शतेन द्रोणकलशम् कुम्भेभ्यामभृणौ सुते स्थालेराप्नोते यजुर्भ्यराप्यन्ते ग्रहे स्तोमाश्च इष्टोतेः छन्दोभिरुक्तासहस्राणि साम्नावभृत आप्यते विलाभ्यर्पक्षाणाप्नोति सोक्तभाग्येन शिवाः संयुनामग्ने संयाजान्वनिष्ठयजुषा यस्थाम् व्रतेन दीक्षामाप्नोति दीक्षयाप्नोति दक्षिणां श्रद्धामाप्नोति
श्रद्धया सत्यमाप्यते एतावद्रूपं यज्ञस्य यद्देवैर्ब्रह्मणा कृतं तदेतत्सर्वमाप्नोति यज्ञसोत्रामणे सुते सुरावङ्गं परिषदज्ञसुवेरै यज्ञज्ञ हिन्मन्दे महिषा नमो दधाना स्वामं दिवि देवता सुमदेवेन्द्रै यजमाना स्मर्ताः रसस्वम्भृत ओषधेषु सोमस्य सोष्णपुराया सुतस्य तेन जन्म यजमानं मदेन सरस्वते मश्विना इन्द्रामग्निमश्विना नमो सरस्वत्य सोनो इन्द्रियाय राजानमिह भक्षयामि यदप्रारिप्तज्ञरसिना स्वतस्य यदिन्द्रो अपि भक्षते अहं ददाम्यमनसेन सोमज्ञ राजानमिह भक्षयामि पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपेतामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षं पितरो मे मदन्त पितरो ते कृपन्त पितराः पितारः त्वं दत्वं पुनन्तो मा पितरः पुनन्तो मा पितामहः पुनन्तो प्रपेतामहः पवित्रेण शतायुषा पुनन्तो मा पितामहः पुनन्तो प्रपेतामहः पवित्रेण शतायुषा विश्वमायुर्व्यश्नवै अग्न आयो हज्ञपवस आसव जमिषञ्जनः आरे बादस्वदुच्छुनाम् पुनन्तो मा देवजनाः पुनन्तो मनसा धियाः पुनन्तो विश्वा भूतानि जातवेदः पुनेहि माम् पवित्रेण पुनेहि मा शुक्रेण देवदेव्यत् अग्ने क्रत्वो क्रतोऽग्निरण यत्ते पवित्रमर्त्यज्ञपितातमन्तरा ब्रह्मतेन पुनेमहे उभाभ्यां देव सवितः पवित्रेण सवेन च मां पुनेहि विश्वतः वैश्वदेवे पुनते देव्यगात्यामिमा भक्ष्य तन्वो वेदपृष्ठाः तया मदन्दस्वदमाध्येषवयस्यामपतयोरहीणाम् ते समानाः समानस पितरो यमराज्ये तेषां लोकस्वधा नमो यज्ञो देवेषु कल्पताम् हे समानाः समानसो जीवेषु मामकाः तेषाज्ञश्रेर्मये कल्पतामस्मिन् लोके शतज्ञसमाः द्वे श्रुते अश्रवं पितॄणामहं देवानामुतमर्त्यानां ताभ्यामिदं विश्वमे जत्समेति यदन्तरा पितरं मातरं च यदज्ञ हविः प्रजननम् अस्त्वदयावेरज्ञ सर्वगणज्ञ स्वस्तये शने पशुशने लोकशन्या भयशने
अग्निस्यजाम्बकुलां मे करोत्वन्नं पयोरेतो अस्मासु धत्ता सर्वाय च पशुपतय इति पशुपतये च नमः नीलग्रीवायेति नीलग्रीवाय च शितिकण्ठायेति शितिकण्ठाय च नमः कपर्दिने च व्युक्तकेशायेति व्युक्तकेशाय च नमः सहस्राक्षायेति सहस्राक्षाय च शतधन्वन इति शतधन्वने च नमः गिरिशाय च शिपिविष्टायेति शिपिविष्टाय च नमः मीढुष्टमायेति मीढुः तमाय च इषुमत इति इषुमते च नमः ह्रस्वाय च वामनाय च नमः बृहते च वर्षीयसे च नमः वृद्धाय च संवृध्वन इति संवृध्वने च नमः अग्र्याय च प्रथमाय च नमः आशवे च अजिराय च नमः शीघ्र्याय च शीभ्याय च नमः ऊर्म्याय च अवस्वन्यायेत्यवस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमः ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजायेति पूर्वजाय च अपरजायेत्यपरजाय च नमः मध्यमाय च अपगल्भायेत्यपगल्भाय च नमः जघन्याय च बुद्धियाय च नमः सोऽभ्याय च प्रतिसर्यायेति प्रतिसर्याय च नमः याम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय च अवसान्यायेत्यवसान्याय च नमः वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवायेति प्रतिश्रवाय च नमः आशुषेणायेत्याशुसेनाय च आशुरथायेत्याशुरथाय च नमः शूराय च अवभिन्दत इत्यवभिन्दते च नमः वर्मिणे च वरूथिने च नमः बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनायेति श्रुतसेनाय च नमः दुन्दुभ्याय च आहनन्यायेत्याहनन्याय च नमः धृष्णवे च प्रमृषायेति प्रमृषाय च नमः दूताय च प्रहितायेति प्रहिताय च नमः निषङ्गिण इति निसङ्गिने च इषुधिमत इति इषुधिमते च नमः तीक्ष्णे शव इति तीक्ष्ण इषवे च आयुधिने च नमः स्वायुधायेति सु आयुधाय च सुधन्वन इति सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः सूद्याय च सरस्याय च नमः
नाद्याय च वैशन्ताय च नमः कूप्याय च अवट्याय च नमः वर्ष्याय च अवर्ष्याय च नमः मेघ्याय च विद्युत्यायेति विद्युत्याय च नमः ईध्र्याय च आतप्यायेत्यातप्याय च नमः वात्याय च रेश्मियाय च नमः वास्तव्याय च वास्तुपायेति वास्तुपाय च नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतय इति पशुपतये च नमः नीलग्रीवायेति नीलग्रीवाय च शितिकण्ठायेति शितिकण्ठाय च पशुपतय इति पशुपतये च नमः उग्राय च भीमाय च नमः अग्रे वधायेत्यग्रे वधाय च दूरे वधायेति दूरे वधाय च नमः हन्त्रे च हनीयसे च नमः वृक्षेभ्यः हरिकेशेभ्य इति हरिकेशेभ्यः नमः ताराय नमः शम्भव इति शम्भवे च मयो भव इति मयः भवे च नमः शङ्करायेति शङ्कराय च मयस्करायेति मयः कराय च नमः शिवाय च शिवतरायेति शिवतराय च नमः तीर्थ्याय च कूल्याय च नमः पार्याय च अवार्याय च नमः प्रतरणायेति प्रतरणाय च उत्तरणायेत्युत्तरणाय च नमः आतार्यायेत्यातार्याय च आलाद्यायेत्यालाद्याय च नमः षष्प्याय च फेन्याय च नमः सिकत्याय च प्रवाह्यायेति प्रवाह्याय च नमः हिरण्याय च प्रपथ्यायेति प्रपथ्याय च नमः किगंशिलाय च क्षयनाय च नमः कपर्दिने च पुलस्तये च नमः गोष्ठ्यायेति गोष्ठ्याय च गृह्याय च नमः तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठायेति गह्वरे स्थाय च नमः हृदयाय च निवेश्प्यायेति निवेश्प्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमः लोप्याय च उलप्याय च नमः ऊर्व्याय च सूर्म्याय च नमः पर्ण्याय च पर्णशद्यायेति पर्णशद्याय च नमः अपगुरमाणायेत्यपगुरमाणाय च अभिघ्नत इत्यभिघ्नते च नमः आखिदत इत्याखिदते च प्रखिदत इति प्रखिदते च नमः वः किरिकेभ्यः देवानां हृदयेभ्यः नमः विक्षीणकेभ्य इति विक्षीणकेभ्यः नमः विचिन्वत्केभ्य इति विचिन्वत्केभ्यः नमः आनिर्हतेभ्य इत्यानिहतेभ्यः नमः आमीवत्केभ्य इत्यामीवत्केभ्यः द्रापे अन्धसः पते दरिद्रत् नीललोहितेति नीललोहित येषां पुरुषाणां येषां पशूनां मा भेः मा अर्हमो इति येषां किञ्चन आममत् या ते रुद्र शिवा तनूः शिवा विश्वाह भेषजीति विश्वाह भेषजी शिवा रुद्रस्य भेषजी तया नः मृडा जीवसे इमां रुद्राय तपसे कपर्दिने क्षयद्वीरायेति क्षयत् वीराय प्रेति भरामहे मतिं यथा नहाशम् असत् द्विपद इति द्विपदे चतुष्पद इति चतुःपदे विश्वं पुष्टं ग्रामे अस्मिन् अनातुरमित्यनातुरं मृडा नः रुद्रा उत नः पयः कृधि क्षयद्वीरायेति क्षयत् वीराय नमसा विधेमते यत् शं छायोः च मनुः आयज इत्यायजे पिता तत् अश्याम तव रुद्रा प्रणीता वितिप्रणीतौ मा नः महान्तम् उत मा नः अर्भकम् मा नः उक्षन्तम् उत मा नः उक्षितम् मा नः वधीः पितरम् मा उत मातरम् प्रियाः
మా నః తనువః రుద్రారీదిషః మా నః తోకే తనయే మా నః ఆయుషి మా నః గోషు మా నః అశ్వేషు రీదిషః వీరాన్ మా నః రుద్రాభామితః వధీః హవిష్మంతః నమసా విధేమాతే. शिखास इति विशिखासः कपर्दिनः ये अन्नेषु विविध्यन्तीति विविध्यन्ति पात्रेषु पिबतः जनान् ये पथां पथिरक्षज इति पथिरक्षजः ऐलवृदाः यव्युधः ये तीर्थानि संज्ञानं विज्ञानं प्रज्ञानं जानदभिजानत् संकल्पमानं प्रकल्पमानमुपकल्पमानमुपक्लुप्तं क्लुप्तं श्रेयो वसीय आयत् सम्भूतं भूतं चित्रः केतुः प्रभानाभान् सम्भान् ज्योतिष्मागस्तेजस्वानातपग्गस्तपन्नभितपन् रोचनो रोचमानः शोभनः शोभमानः कल्याणः. నెలమూడు శోభనాలు నీకు నతనికి తగును నెలమూడు
శోభనాలు నీకు నతనికి తగును కలకాలము నిత్య కళ్యాణమమ్మ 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 నెలమూడు శోభనాలు నీకు నతనికి తగును కలకాలము నిత్య కళ్యాణమమ్మ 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 రామనామమతనిది రామవు నీవైతేను చామన వర్ణమతడు చామవు నీవు రామనామమతనిది రామవు నీవైతేను చామన వర్ణమతడు చామవు నీవు వామనుడందురతని వామనయనవు నీవు వామనుడందురతని వామనయనవు నీవు ప్రేమ భూమికిద్దరికి పేరు బలమొకటే కళ్యాణమమ్మ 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 హరి పేరాతనికి హరిణే క్షణవు నీవు కరిగా చెదాను నీవు కరియానవు హరి పేరాతనికి హరిణే క్షణవు నీవు కరిగా చెదాను నీవు కరియానవు సరి జలధి శాయి జలధి కన్యవు నీవు సరి జలధి శాయి జలధి కన్యవు నీవు బెరసి మీ ఇద్దరికి పేరు బలమొకటే కళ్యాణమమ్మ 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 జలజనాభుడతడు జలజముఖివి నీవు అలమేలు మంగవు నిన్నలమే తాను జలజనాభుడతడు జలజముఖివి నీవు అలమేలు మంగవు నిన్నలమే తాను ఇలలో శ్రీ వెంకటేశుడిటు నిన్ను రానమోచే ఇలలో శ్రీ వెంకటేశుడిటు నిన్ను రానమోచే పిలిచి పేరు చెప్పే పేరు బలమొకటే కళ్యాణమమ్మ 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 నెలమూడు శోభనాలు నీకు నతనికి తగును కలకాలము నిత్య కళ్యాణమమ్మ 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 కళ్యాణమమ్మ
इति सृकावन्तः निषङ्गिण इति निसङ्गिनः ये एतावन्तः च भूयागुंसः च दिशः रुद्राः वितस्थिर इति वीतस्थिरे सहस्रयोजन इति सहस्रयोजने अवेति धन्वानि तन्मसि नमः रुद्रेभ्यः ये पृथिव्या ये अन्तरिक्षे ये दिवि येषाम् अन्नं वातः वर्षम् इषवः तेभ्यः दश प्राचीः दश दक्षिणा दश प्रतीचीः दश उदीचीः दश ऊर्ध्वाः तेभ्यः नमः ते नः मृडयन्तु ते यं विष्मः यः च नः द्वेष्टि तं वः जम्भे दधामि अश्मन् ऊर्जं पर्वते शिश्रियाणां वाते पर्जन्ये वरुणस्य शुष्मे अद्भ्य इत्यतुभ्यः ओषधीभ्य इत्योषधीभ्यः वनस्पतिभ्य इति वनस्पतिभ्यः अधीति संभृता संभृता अन्तां नः इषम् ऊर्जं धत्ता मरुतः सगम्रराणा इति संरराणाः अश्मन् ते एक्षुत अमुं ते एषुक् रुच्छतु यं द्विष्मः समुद्रस्य त्वा अवाकया अग्ने परीति व्ययामसि पावकः अस्मभ्यमित्यस्माभ्यं शिवः भवाहिमस्य त्वा जरायुणा अग्ने परीति व्ययामसि पावकः अस्मभ्यमित्यस्माभ्यं शिवः भवा उपेति ॐ यो दीक्षामतिरेचयति सप्ताहं प्रचरन्ति सप्तवैशीर्षण्याः प्राणाः प्राणादीक्षा प्राणैरेव प्राणान् दीक्षामवरुन्धे पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथ इयं वै पूर्णाहुतिः अस्यामेव प्रतितिष्ठति ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा